नमो नमः सर्वेभ्यः। प्रियवाक्यप्रदानेन सर्वे तुष्यन्ति जन्तवः। तस्मात् प्रियं हि वक्तव्यं वचने का दरिद्रता। प्रियाः संस्कृतसमाराधकाः श्रोतारः प्रियवाक्यैः लसिते अलङ्कृते च अस्मिन् संस्कृतसाप्ताहिकीति प्रसारणे अहं पुनीतत्रिपाठी भवतां समेषाम् अभिनन्दनं करोमि, नमस्करोमि च। मे श्रोतृगणाः निरन्तर कार्यपथि गम्यमानः एव मनुष्यः निश्चप्रचं स्वीय लक्ष्यं समर्जयति। अतएव कार्यक्रमोऽयं प्रतिदिनं नैरन्तर्येण अधिगच्छति। अनेकान् विषयान् प्रसंगान् च आश्रित्य आगच्छन्तु। साम्प्रतं शृण्वन्तु कार्यक्रमस्य सुभाषितक्रमम्, यः श्रावयति ऋचा झा। विद्वत्त्वं च नृपत्वं च नैव तुल्यं कदाचन। स्वदेशे पूज्यते राजा, विद्वान् सर्वत्र पूज्यते। श्रोतारः कस्यचिदपि कार्यक्रमस्य उत वा विवरणस्य प्रसंग अपेक्षितो भवेत्, येन कारणेन विषयः सुस्पष्टो भविता। एतदर्थम् एतस्मिन् कार्यक्रमेऽपि प्रसंगं गायति सुमधुरस्वरेण अस्माकं सहयोगी ललितमोहनः तिवारी। जय भगवती देवी नमो वरदे, जय पाप विनाशिनी बहुफलदे, जय शुंभ निशुंभ कपाल धरे, प्रणमामि तु देवी नरार्ति हरे। जय चंद्र दिवाकर नेत्र धरे, जय पावक भूषित वक्त्रवरे, जय भैरव देह निलीन परे, जय अंधक दैत्य विशोष करे। जय भगवती देवी नमो वरदे, जय पाप विनाशिनी बहुफलदे, जय शुंभ निशुंभ कपाल धरे, प्रणमामि तु देवी नरार्ति हरे। अयि सुरभारती समुपासकाः, अधुना यदा समाजे संक्षेपेण व्याख्यया एव जनानां जीवनं प्रचलति, तदा अस्मिन्नेव कार्यक्रमेऽपि संक्षेपेण जवीयगत्या च साप्ताहिकी वार्ताः पठति अस्माकं सहयोगिनी साधना शर्मा। प्रधानमन्त्री नरेन्द्र मोदी ब्रिटेन प्रधानमन्त्रिणा सह वार्तां कृतवान्। नवी मुम्बय्यां विमानस्थानकं समेत्य परियोजनाः उद्घाटिताः। राष्ट्रपतिः द्रौपदी मुर्मुः 3 दिवसीय गुजरात यात्रायाम्। रक्षामन्त्री राजनाथ सिंहः कैनबेरां प्राप्तवान्। निर्वाचन आयोगेन वृद्ध दिव्यांग मतदातृभ्यः डाक मतपत्र सेवा प्रदत्ता। फ्रांस देशस्य राष्ट्रपतिः इमैनुअल मैक्रोन नूतनं प्रधानमन्त्रिणं नियोजयिष्यति। वैश्विक अर्थव्यवस्थायां 3% वृद्धिः इति अन्ताराष्ट्रिय मुद्राकोषः प्रोक्तवान्। अमेरिका, जापान, ऑस्ट्रेलिया देशेभ्यः 3 वैज्ञानिकाः रसायनशास्त्रे नोबेल पुरस्कारं लभन्ते। काशी विश्वनाथ धाम परियोजनायाः उत्तरप्रदेशस्य अर्थव्यवस्थायां प्रमुखं योगदानम्। भारतीया तनु जूडो विश्वस्पर्धायां प्रथमं पदकं लब्धवती। मे प्रियाः बान्धवाः, आयान्तु सम्प्रति शृण्वन्तु ज्ञानविज्ञान प्रभागः। साक्षात्कारे प्रभागेऽस्मिन् त्रिपुरास्थितस्य राष्ट्रिय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य ज्योतिष विभागे सहायकाचार्याः डॉक्टर यज्ञदत्त शर्मा महाभागाः। तैः समं संवादं करोति अस्माकं सहयोगी सुरेश चंद्र शर्मा। शृण्वन्तु तावत्। ज्योतिषामयनं चक्षुः निरुक्तं श्रोत्रमुच्यते। पाणिनीय शिक्षायां प्रतिपादितः वेदांग प्रमुखः एषः ज्योतिषशास्त्र विषयः अद्य अस्माकं संवाद प्रभागस्य मुख्याधारः।
मित्राणि एतस्मिन् विषये संवादाय अद्य आकाशवाण्याम् अस्माभिः सह समुपस्थिताः सन्ति त्रिपुरा राज्यस्थस्य केन्द्रीय संस्कृत विश्वविद्यालयस्य एकलव्य परिसरस्य ज्योतिष विद्याशाखायाः सहायकाचार्याः डॉक्टर यज्ञदत्त शर्मा वर्याः। यज्ञदत्त वर्याणां वयम् आकाशवाणी पक्षतः हार्दिकम् अभिनन्दनं स्वागतं च कुर्मः। नमः शंकर शारदाभ्यां श्री गुरुभ्यो नमः। सर्वेभ्यः सादरं प्रणामाः। आकाशवाण्यां ये कर्मयोगिनः सन्ति तेषां समेषां हार्दिकम् अभिनन्दनम्। ये महता परिश्रमेण संस्कृत समाचारान् विचारान् च आकाशवाणी माध्यमेन प्रसारयन्ति कार्यक्रमस्यास्य पृच्छकानां डॉक्टर सुरेशवर्याणामपि अभिनन्दनं करोमि। यज्ञदत्त महाभागाः, सर्वप्रथमं वयं प्रष्टुमिच्छामः यत् एतस्मिन् वैज्ञानिकयुगे ज्योतिषशास्त्रस्य महत्त्वं किम्, अपि च अनेन कथं जनाः आत्मकल्याणं कर्तुं शक्नुवन्ति इति विषये भवतां सद्विचाराः। सुरेश शर्मा महोदय, भवताम् अयं प्रश्नः अतीव प्रासङ्गिकः। अस्मिन् वर्तमान वैज्ञानिक युगेऽपि ज्योतिषशास्त्रस्य व्यर्थता नास्ति, यतोहि ज्योतिषशास्त्रमपि विज्ञानमेव अस्ति। सिद्धान्त ज्योतिषे अंकगणितं, बीजगणितं, ग्रहगणितं, गोलगणितादिकं प्रतिपाद्यते। एते सर्वेऽपि विषयाः वैज्ञानिकाः एव। अतएव भास्कराचार्यः त्रुट्यादि प्रलयान्तकालकलना इत्यादिना सिद्धान्त ज्योतिषस्य लक्षणं कृतवान्। यदा पाश्चात्याः गणनाम् अपि न जानन्ति स्म, तदा अस्माकं ऋषिभिः आधुनिकयन्त्रं विना योगबलेन न केवलं ग्रहाणां संख्या विषये अपि तु तेषां गति, स्थिति, कक्षाक्रम, चन्द्रग्रहण, सूर्यग्रहणादि वैज्ञानिक विषयाणां प्रतिपादनं कृतवन्तः, यत् इदानीमपि जनानां कौतुकं जनयति। एवं विधस्य सिद्धान्त ज्योतिषस्य प्रवृत्तिः फलज्योतिषस्य कृतेव विद्यते। फलिज्योतिषमपि विज्ञानमेव वर्तते। यदि सिद्धान्त ज्योतिषं बीज रूपमस्ति, तदा फलिज्योतिषमपि फलरूपमस्ति। सिद्धान्त ज्योतिषं विना फलिज्योतिषस्य सार्थकता न विद्यते। सिद्धान्त ज्योतिष माध्यमेन गणितादिबलेन अस्माभिः कस्यापि जातकस्य जन्म विवरणादि माध्यमेन कुण्डली निर्माणं क्रियते। तदनन्तरं फलादेशादिकम् अस्माभिः उच्यते। तत्र यदि जन्मनक्षत्रम् अश्विनी नक्षत्रम् इति यदि उच्यते, तदा अस्य कोऽर्थः इति चेत् जन्मसमये चन्द्रः आकाशे अश्विनी नक्षत्रे आसीत्। एवमेव पञ्चाङ्गेषु अपि पश्यन्तु, तत्र तिथिः, नक्षत्र, वार इत्यादि विषयाः प्रतिपाद्यन्ते। तत्र तिथिः नाम चन्द्रस्य दिनम्, अर्थात् सूर्यचन्द्रमसोः 12 अंश तुल्यान्तरं तत्र भवति। अपि च सिद्धान्त ज्योतिषे समय विषये अपि अत्यन्त सूक्ष्मरीत्या प्रतिपादनं कृतं वर्तते। तत्र त्रुट्यादि इत्यत्र त्रुटि शब्दस्य कः अर्थ इति चेत् वर्तमान सेकेंड इत्यस्य अत्यन्तं सूक्ष्म भागः, अर्थात् वर्तमान यत् सेकेंड विद्यते तदापेक्षया 40,000,032 लक्ष तुल्य भागेभ्यः सूक्ष्मतमा वर्तते त्रुटि। तादृशस्य सूक्ष्मातिसूक्ष्मकालस्य अत्र विवेचना कृता वर्तते। अतः नितान्तं वैज्ञानिकं विषयम्। अपि च फलिज्योतिषं यद् मनुष्याणां पूर्वार्जित शुभाशुभादिफलान् प्रतिपादयति, तेन कदा रोगः भविष्यति,
कदा धनादि पदादि शुभ फलं प्राप्स्यते इत्यादि ज्ञानमपि ज्योतिषमाध्यमेन कर्तुं शक्यते। यदि रोगादिकं भवति चेत् तस्य पूर्वज्ञानं कृत्वा जपहोम चिकित्सादिभिः तस्य शमनं कर्तुं शक्यते। अपि च वास्तुशास्त्रविषये अपि तत्र भूरिशः विचारा विद्यन्ते। कथं वास्तुशास्त्रदृष्ट्या गृहनिर्माणं क्रियते चेत् साधारणे लघुगृहे अपि राजप्रासादमिव सुखं प्राप्तुं शक्यते। यदि वास्तुशास्त्रं विना अस्माभिः राजप्रासादमपि निर्मीयते तदा तत्रापि सुखं न लभ्यते। अपि च वृष्टिज्ञान दकारगल देश विप्लवादयः नैके विषयाः तत्र वैज्ञानिकरूपेण सन्ति। शर्म महोदयाः भवद्भिः प्रतिपादितैः शास्त्रीयवचोभिः वयम् आनन्दिताः। महाभागाः सम्प्रति प्रश्नः यत् ज्योतिषिकानां विषये क्वचित् समाजे या हेयभावना वर्तते तत्र कारणं किम्, अपि च किं निवारणं भवितुम् अर्हति, अस्माकं श्रोतारः ज्ञातुमिच्छामः। भवताम् अयमपि प्रश्नः अतीव प्रासङ्गिकः विद्यते। यदा अन्यैः मार्गैः जनानां दुःखस्य शमनं न भवति तदा आस्थान्वितजनाः अतितमां श्रद्धामावहन्तः ज्योतिषिकम् उपसर्पन्ति। सामान्यजनानां कृते ते सर्वेपि ज्योतिषकाः भवन्ति, ये यत्र तत्र उपविष्टाः नगरग्रामेषु भ्रमन्तः वा फलप्रवचनपरा भवन्ति, अथवा कुहुकविद्यायां निपुणाः, केचन करणपिशाचनियादि विद्यासु कुशलाः, अथवा कस्यचित् शरीरे कस्यचित् देवस्य आवेशमाध्यमेन केचन फलादेशं कुर्वन्ति। परञ्च न एते ज्योतिषिकाः अपि तेषां फलादेशः न मन्तव्य इति वराहमिहिराचार्याणां मतं विद्यते। कुहुकावेशपिहितैः करणोपश्रुतिहेतुभिः कृतादेशो न मन्तव्य न सदैववित् इति। अनेन जनानां दुःखशमनं न भवति, अपि तु इतोपि वर्धते। अपि च केचन अशास्त्रीय कुयोगान् प्रचारयन्ति, जनेषु भयमुत्पादयन्ति। यथा कालसर्प नामकः एकः कुयोगः प्रसिद्धतमः जगति विद्यते। वस्तुतः अस्य योगस्य कुत्रापि शास्त्रे प्रमाणं न लभ्यते। तेनापि केचन ज्योतिषशास्त्रं ज्योतिषीं वा निन्दन्ति, अथवा यः ज्योतिषशास्त्रस्य सम्यक्तया अध्ययनं विना आत्मानं ज्योतिषिकं ख्यापयति, फलादेशं वा करोति, तेनापि जनाः वञ्चिताः भवन्ति। अपि च लोभादिकारणानि अपि सन्ति येन समाजे ज्योतिषशास्त्रस्य ज्योतिषिकस्य च केचन निन्दनं कुर्वन्ति। अस्याः समस्यायाः निवारणं तु जनैः सह मिलित्वा अस्माभिरेव कर्तव्यम्। समाजे ज्योतिषविद्यायाः सरलरूपेण प्रचारः प्रसारः अथवा जागरूकता अभियानशिबिरमाध्यमेनापि जनानां तत्र एतादृश्यः समस्याः अथवा भ्रान्त्यः दूरीकर्तुं शक्यन्ते। अस्तु शोभनम् आचार्यवर्याः। संवादप्रभागस्य अन्तिमे चरणे आकाशवाण्याः श्रोतृवर्येभ्यः भवतां सन्देशः कः, एवं च केन प्रकारेण ज्योतिषशास्त्र अध्येतारः जीवने समाजे च आदर्शमयाः भवितुं शक्नुवन्ति इति विषये भवच्छ्रीमुखेन आशीर्वचांसि प्रार्थयामि। एवं नूनम् तत्रादौ श्रोतृवर्येषु ये ज्योतिषशास्त्र अध्येतारः सन्ति तेषु मम निवेदनं यत् यथा समये यथाविधि उपनयनादि वैदिक संस्कारान् कृत्वा व्याकरणं पठेत्। ततः परम् अंकगणितं बीजगणितं पठित्वा सिद्धान्त ज्योतिषं पठेत्। ततः होराशास्त्रं संहिताशास्त्रम् अपि पठित्वा सदाचारपरः मन्त्रानुष्ठान तत्परो भवेत्। उक्तमपि
होरापार समुद्र पार गमने नूनं समर्थो महान् पाट्याख्ये गणिते च बीज गणिते यो दर्भगर्भाग्रधीः सिद्धान्ते स्फुटवासना प्रकथने भेदैरनेकैर्युते गोले स्यात् कुशलः स एव गणको योग्यः फलादेशके। कार्यक्रमेऽस्मिन् उपस्थितेभ्यः श्रोतृवर्येभ्यः मदीयाः हार्दाः धन्यवादाः, सादरं प्रणामाः। जयतु संस्कृतं, जयतु भारतम्। यज्ञ दत्त महोदयाः ज्योतिष विद्याशास्त्र विषये ये विचाराः भवद्भिः प्रकटिताः तैः वयम् अस्माकं श्रोतारश्च धन्याः हर्षातिरेकयुताश्च। पौनः पुण्येन भवद्भ्यः हार्दिकं धन्यवादं ज्ञापयामि, सादरं प्रणामाः, नमो नमः। प्रियाः श्रोतारः, संस्कृत जगति नानाविधाः कार्यक्रमाः, कार्यशालाः, संगोष्ठयश्च त्रिगोच्चरी भवन्ति। दिग्दर्शन प्रभागे कानि कानि कार्याणि विधीयमानानि इति प्रतिपादयति मम सहयोगिनी सुषमा कुमारी। समाजे प्रचलितानां वेदानां विषये दुर्भावनाः दूरीकर्तुं श्री लाल बहादुर शास्त्री राष्ट्रिय संस्कृत विश्वविद्यालये नवदेहल्याम् उज्जैन स्थिरस्य महर्षि सांदीपनि राष्ट्रिय वेद विद्या प्रतिष्ठानस्य सहयोगेन सभी के लिए वैदिक कक्षाएं इति कार्यक्रमस्यान्तरे प्रति शनिवासरयोः राजपत्रित अवकाशानि विहाय अपराह्णे 1:00 2:00 स्वर्ण जयन्ती सदनस्य मध्ये विशिष्ट वैदिक व्याख्यानानि भविष्यन्ति। केन्द्रीय संस्कृत विश्वविद्यालय भोपाल परिसरे आगामी शैक्षणिक सत्राय भारतीय संगीत, वाद्य संगीत, भरतनाट्यम, श्रीमद् भगवद गीता पाठ्यक्रमाणां कृते ऑनलाइन आवेदन प्रवेश सूचना परिसरस्य वेबसाइट फलके प्रकाशितानि सन्ति। मे मित्राणि आयान्तु, बालेभ्यः विनिर्मिता सुसज्जिता च बालवल्लरीति अनुभागं शृण्वन्तु। प्रभागोऽयं कथयति अस्माकं सहयोगी जतिन शर्मा। कृष्ण कृष्ण आमम्ब दुग्धं पीतं न अम्ब वदसि असत्यं न अम्ब मुखमुद्घाटय हा हा हा। कृष्ण कृष्ण आमम्ब दधिजम् अशितं न अम्ब वदसि असत्यं न अम्ब मुखमुद्घाटय हा हा हा। कृष्ण कृष्ण आमम्ब मृत्तिका भुक्ता न अम्ब वदसि असत्यं न अम्ब मुखमुद्घाटय हा हा हा। प्रियाः बान्धवाः, भारतं स्वकीय पारस्परिक प्रेम्णे स्नेहाय एकतायै च ज्ञायते। नाना धर्म जाति भाषा भाषितेऽस्मिन् राष्ट्रे एकतां स्वीय स्थानं भजते। एताम् एकतां विभिन्न भाषासु कथयति अस्माकं सहयोगी मुदिता वेतालः। प्रथमं वाक्यमस्ति, उपनिषदः हिन्दूधर्मस्य महत्वपूर्णाः श्रुतिधर्मग्रन्थाः सन्ति। पहला वाक्य है, उपनिषद हिंदू धर्म के महत्वपूर्ण श्रुति ग्रंथ हैं। कुमाऊनी में उपनिषद हिंदू धर्मक बहुते महत्वपूर्ण श्रुति धर्म ग्रंथ हैं। द्वितीयं वाक्यमस्ति, उपनिषदां संख्या अष्टोत्तरैकशतप्राया अस्ति। दूसरा वाक्य है, उपनिषदों की संख्या लगभग 108 है। कुमाऊनी में उपनिषद लगभग 108 हैं। तृतीयं वाक्यमस्ति, मुख्याः उपनिषदः 13 सन्ति। तीसरा वाक्य है, मुख्य उपनिषद 13 हैं। कुमाऊनी में मुख्य उपनिषद 13 हैं। प्रियाः श्रोतारः, भवतां समेषां प्रतिपुष्टि प्रक्रियाः अस्मभ्यं सर्वदा प्रेरणादायका भवति। एतदर्थं भवन्तः कार्यक्रम सम्बद्धाः स्वकीय प्रतिक्रियाः अस्माकं ईमेल सङ्केते प्रेषयन्तु। ईमेल सङ्केतो वर्तते nsdsanskrit@gmail.com। साम्प्रतं भित्तौ स्थापिता घटिका सूचयति गमनवेलाम्।
आगामि सप्ताहे नवीनम् अङ्कमादाय उपस्थिताः भविष्यामः। सम्प्रति अनुज्ञापयन्तु भवन्तः सर्वेभ्यः सादरम् अभिवादनम्। नमो नमः। जयतु संस्कृतम्, जयतु भारतम्।